ॐ सौः श्रीवाणी मानितायै नमः। ॐ सौः मात्रे नमः। ॐ सौः शृङ्गाररुचये नमः। ॐ सौः उज्ज्वलायै नमः। ॐ सौः शृङ्गारमण्डनप्रीतायै नमः। ॐ सौः चतुष्पदनिवासभुवे नमः। ॐ सौः श्यामलाङ्ग्यै नमः। ॐ सौः मदोन्मत्तायै नमः। ॐ सौः श्यामायै नमः। ॐ सौः रत्नाङ्गभूषण्यै नमः। ॐ सौः ब्रह्मा विष्णुमहेशादिपूजितायै नमः। ॐ सौः भगमालिन्यै नमः। ॐ सौः परब्रह्मात्मिकायै नमः। ॐ सौः बालाम्बायै नमः। ॐ सौः भव्यभावितायै नमः। ॐ सौः शक्त्यै नमः। ॐ सौः सप्तकोटिमहामन्त्रदीपिकारक्षभूमिकायै नमः। ॐ सौः सङ्गीतलोलायै नमः। ॐ सौः सावित्र्यै नमः। ॐ सौः शब्दब्रह्ममय्यै नमः। ॐ सौः परायै नमः। ॐ सौः षट्पदभ्रमर्यै नमः। ॐ सौः सामवेदरूपायै नमः। ॐ सौः सरस्वत्यै नमः। ॐ सौः षट्चक्रमध्यनिलयायै नमः। ॐ सौः सम्पूर्णायै नमः। ॐ सौः सकलेश्वर्यै नमः। ॐ सौः कुलेश्वर्यै नमः। ॐ सौः कुलान्तस्थायै नमः। ॐ सौः कुल्लायै नमः। ॐ सौः कुलपताकिन्यै नमः। ॐ सौः कामेश्वर्यै नमः। ॐ सौः कामकलायै नमः। ॐ सौः कालिकायै नमः। ॐ सौः कामकोटिकायै नमः। ॐ सौः काकिन्यादिमहाशक्तिरूपिण्यै नमः। ॐ सौः कामदेवतायै नमः। ॐ सौः पञ्चकृत्यपरेशान्यै नमः। ॐ सौः परब्रह्मस्वरूपिण्यै नमः। ॐ सौः तार्तीयायै नमः। ॐ सौः तत्त्वभूषाढ्यायै नमः। ॐ सौः तापसानन्ददायिन्यै नमः। ॐ सौः चक्रराजेश्वर्यै नमः। ॐ सौः चतुर्थस्वरविग्रहायै नमः। ॐ सौः 38 कलारूपायै नमः। ॐ सौः मण्डलत्रयमध्यगायै नमः। ॐ सौः 94 भोगायै नमः। ॐ सौः चराचरमय्यै नमः। ॐ सौः शिवायै नमः। ॐ सौः सर्वशक्तिविलासैक्यभूमये नमः। ॐ सौः सर्वाङ्गसुन्दर्यै नमः। ॐ सौः पञ्चविद्यात्मिकायै नमः। ॐ सौः पञ्चावस्थातीतायै नमः। ॐ सौः परात्परायै नमः। ॐ सौः स्वच्छन्दानन्दसन्दोहायै नमः। ॐ सौः स्वप्रकाशायै नमः। ॐ सौः मङ्गलायै नमः। ॐ सौः परायै नमः। ॐ सौः त्रिनेत्रपूरितायै नमः। ॐ सौः त्रिस्थायै नमः। ॐ सौः त्रिकोणान्तरदीपिकायै नमः। ॐ सौः त्रिपुरायै नमः। ॐ सौः त्रिगुणातीतायै नमः। ॐ सौः त्रिजगज्जनमोहिन्यै नमः। ॐ सौः प्रेतासनप्रियायै नमः। ॐ सौः सारायै नमः। ॐ सौः चारवे नमः। ॐ सौः भीमायै नमः। ॐ सौः भङ्गभिदापहायै नमः। ॐ सौः महामायायै नमः। ॐ सौः मधुप्रीतायै नमः। ॐ सौः मदिराक्ष्यै नमः। ॐ सौः मदालसायै नमः। ॐ सौः महेशमग्नायै नमः। ॐ सौः मातङ्ग्यै नमः। ॐ सौः मन्मथाराध्यपादुकायै नमः। ॐ सौः श्रीमत्यै नमः। ॐ सौः चिदचिद्रूपायै नमः। ॐ सौः ह्रीं नमः। ॐ सौः हेतुवर्जितायै नमः। ॐ सौः श्रीमत्यै नमः। ॐ सौः क्लीं कार्यै नमः। ॐ सौः गिरिजायै नमः। ॐ सौः गुह्यायै नमः। ॐ सौः हैमवत्यै नमः। ॐ सौः अम्बिकायै नमः। ॐ सौः शुभायै नमः। ॐ सौः मालिन्यै नमः। ॐ सौः दीपिन्यै नमः। ॐ सौः पञ्चरत्नसिंहरूपिण्यै नमः। ॐ सौः सर्वोन्नतायै नमः। ॐ सौः अनुत्तराख्यायै नमः। ॐ सौः षडाम्नाय प्रकीर्तितायै नमः। ॐ सौः षड्गुणैश्वर्यसम्पन्नायै नमः। ॐ सौः षड्विधैक्यपरायणायै नमः। ॐ सौः नवचक्रेश्वर्यै नमः। ॐ सौः पूज्यायै नमः। ॐ सौः नवनाथात्मभावितायै नमः। ॐ सौः नवमुद्राञ्चितायै नमः। ॐ सौः नानानामरूपविलक्षणायै नमः। ॐ सौः दुरितेन्धनदावाग्नये नमः। ॐ सौः दुर्गायै नमः। ॐ सौः दुर्गतिहारिण्यै नमः। ॐ सौः काल्यै नमः। ॐ सौः कराल्यै नमः। ॐ सौः कङ्काल्यै नमः। ॐ सौः कालरात्र्यै नमः। ॐ सौः कपालिन्यै नमः। ॐ सौः कबलीकृतनिःशेषायै नमः। ॐ सौः तत्त्वज्ञानस्वरूपिण्यै नमः। सौः। ॐ।